नारायण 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 नारायण। अथ नारद भक्ति सूत्र अथातो भक्तिं व्याख्यास्यामः। सा त्वस्मिन् परम प्रेम रूपा अमृतस्वरूपा च यल्लब्ध्वा पुमान् सिद्धो भवति अमृतो भवति तृप्तो भवति। यत्प्राप्य न किंचिद् वाञ्छति न शोचति न द्वेष्टि न रमते नोत्साही भवति। यज्ञात्वा मत्तो भवति स्तब्धो भवति आत्मारामो भवति। सा न कामयामानां निरोधरूपत्वात् निरोधस्तु लोकवेदव्यापारन्यासः तस्मिन्ननन्यता तद्विरोधिषु उदासीनता च अन्याश्रयाणां त्यागो अनन्यता। लोके वेदेषु तदनुकूलाचरणं तद्विरोधिषु उदासीनता। भवतो निश्चयदार्ढ्यादूर्ध्वं शास्त्ररक्षणम् अन्यथा पातित्याशङ्कयां लोकोऽपि तावदेव। किन्तु भोजनादिव्यापारस्त्वा शरीरधारणावधि तल्लक्षणानि वाच्यं दिनानामतभेदात् पूजादिष्वनुराग इति पाराशर्यः कथादिष्विति गर्गः आत्मरत्यविरोधेनेति शाण्डिल्यः। नारदस्तु तदर्पिताखिलाचारता तद्विस्मरणे परमव्याकुलतेति। अस्त्येवमेवं यथा व्रजगोपिकानां तत्रापि न माहात्म्यज्ञानविस्मृत्यपवादः तद्विहीनं जाराणामिव। नास्त्येव तस्मिंस्तत्सुखसुखित्वं सा तु कर्मज्ञानयोगेभ्योऽप्यधिकतरा। फलरूपत्वात् ईश्वरस्याप्यभिमानद्वेषित्वात् दैन्यप्रियत्वाच्च तस्या ज्ञानमेव साधनमित्येके अन्योन्याश्रयत्वमित्यन्ये। स्वयं फलरूपतेति ब्रह्मकुमाराः राजगृहभोजनादिषु तथैव दृष्टत्वात् न तेन राजपरितोषः क्षुधा शान्तिरिवा। तस्मात् सैव ग्राह्या मुमुक्षुभिः तस्याः साधनानि गायन्त्याचार्याः। तत्तु विषयत्यागात् सङ्गत्यागाच्च अव्यावृतभजनात् लोकेऽपि भगवद्गुणश्रवणकीर्तनात्। मुख्यतस्तु महत्कृपयैव भगवत्कृपालेशाद्वा महत्सङ्गस्तु दुर्लभो गम्यो मोघश्च लभ्यतेऽपि तत्कृपयैव। तस्मिंस्तज्जनिभेदाभावात् तदेव साध्यतां दुस्सङ्गः सर्वथैव त्याज्यः। कामक्रोधमोहस्मृतिभ्रंशबुद्धिनाश सर्वनाशकारणत्वात् तरङ्गायिता अपि मे सङ्गात् समुद्रायन्ति। कस्तरति मायां यः सङ्गां त्यजति। यो महानुभावं सेवते निर्ममो भवति। यो विविक्तस्थानं सेवते। यो लोकबन्धमुन्मूलयति निस्त्रियै गुण्यो भवति। योगक्षेमं त्यजति यः कर्मफलं त्यजति कर्माणि सन्न्यस्यति ततो निर्द्वन्द्वो भवति। वेदानपि सन्न्यस्यति केवलमविच्छिन्नानुरागं लभते। सतरति स लोकांस्तारयति अनिर्वचनीयं प्रेमस्वरूपं मूकस्वादनवत् प्रकाशते क्वापि पात्रे गुणरहितं कामनारहितं प्रतिक्षणवर्धमानमविच्छिन्नं सूक्ष्मतरमनुभवरूपम्।
तत्प्राप्य तदेवावलोकयति तदेव शृणोति तदेव भाषयति तदेव चिन्तयति। गौणी त्रिधा गुणभेदादार्तादिभेदाद्वा उत्तरस्मादुत्तरस्मात् पूर्वपूर्वाश्रेयाय भवति। अन्यस्मात् सौलभ्यं भक्तौ प्रमाणान्तरस्यानपेक्षत्वात् स्वयं प्रमाणत्वात् शान्तिरूपात् परमानन्दरूपाच्च लोकाहानो चिन्ता न कार्या निवेदितात्मलोकवेदत्वात् न तदसिद्धौ लोकव्यवहारो हेयः किन्तु फलत्यागस्तत्साधनं च कार्यमेव। स्त्रीधननास्तिकवैरिचरित्रं न श्रवणीयम् अभिमानदम्भादिकं त्याज्यं तदर्पिताखिलाचारः सन् कामक्रोधाभिमानादिकं तस्मिन्नेव करणीयम्। त्रिरूपभङ्गपूर्वकं नित्यदासनित्यकान्ता भजनात्मकं वा प्रेमैव कार्यं भक्ता एकान्तिनो मुख्याः कण्ठावरोधरोमाञ्चाश्रुभिः परस्परं लपमानाः पावयन्ति कुलानि पृथिवीं च। तीर्थीकुर्वन्ति तीर्थानि सुकर्मि कुर्वन्ति कर्माणि सच्छास्त्रे कुर्वन्ति शास्त्राणि तन्मयाः मोदन्ते पितरो नृत्यन्ति देवताः सनाथा चेयं भूर्भवति। नास्ति तेषु जातिविद्यारूपकुलधनक्रियादिभेदः यतस्तदीयाः बाधो नावलम्ब्यः बाहुल्यावकाशादनियतत्वाच्च। भक्तिशास्त्राणि मननीयानि तदुद्बोधककर्माण्यपि करणीयानि। सुखदुःखेच्छालाभादि त्यक्ते काले प्रतीक्ष्यमाणे क्षणार्धमपि व्यर्थं न नेयम्। अहिंसा सत्यशौचदय्यास्तिक्यादि चारित्र्याणि परिपालनीयानि। सर्वदा सर्वभावेन निश्चिन्तितैर्भगवानेव भजनीयः। सकीर्त्यमानः शीघ्रमेवाविर्भवति अनुभावयति च भक्तान्। त्रिसत्यस्य भक्तिरेव गरीयसे गुणमाहात्म्यासक्ति रूपासक्ति पूजासक्ति स्मरणासक्ति दास्यासक्ति सख्यासक्ति कान्तासक्ति वात्सल्यासक्त्यात्मनिवेदनासक्ति तन्मयतासक्ति परमविरहासक्ति रूपा एकधाप्येकादशधा भवति। इत्येवं वदन्ति जनजल्पनिर्भया एकमताः कुमारव्याससुखशाण्डिल्य गर्गविष्णुकौण्डिन्य शेषोद्धवारुणि वलिहनुमद्विभीषणादयो भक्त्याचार्याः। य इदं नारद प्रोक्तं शिवानुशासनं विश्वसिते श्रद्धते सप्रेष्ठं लभते सप्रेष्ठं लभत इति। नारायण नारायण नारायण।